चतुर्विंशः सर्गः ताटकावनप्रवेशः। ततः प्रभाते विमले कथान्निकमरिन्दमौ विश्वामित्रं पुरस्कृत्य नद्यास्तीरमुपागतौ। ते च सर्वे महात्मानो मुनयः संश्रितव्रताः उपस्थाप्य शुभां नावं विश्वामित्रमथाब्रुवन्। आरोहतु भवान्नावं राजपुत्रपुरस्कृतः अरिष्टं गच्छ पन्थानं मा भूत्कालस्य पर्ययः। विश्वामित्रस्तथेत्युक्त्वा तान् ऋषीन् अभिपूज्य च ततारसहितस्ताभ्यां सरितं सागरङ्गमां। ततः श्रुत्वा तं शब्दं तोयसंरम्भवर्धितं मध्यमागम्य तोयस्य सह रामः कनीयसा। अथ रामः सरिन्मध्ये पप्रच्छ मुनिपुङ्गवं वारिणो भिद्यमानस्य किमयं तुमुलोध्वनिः। राघवस्य वचः श्रुत्वा कौतूहलसमन्वितं कथयामास धर्मात्मा तस्य शब्दस्य निश्चयम्। कैलासपर्वते राममनसा निर्मितं सरः ब्रह्मणा नरशार्दूलतेनेदं मानसंसरः। तस्मात् शुश्राव सरसः सायोध्यामुपगूहते सरः प्रवृत्ता सरयूः पुण्या ब्रह्मसरश्च्युता। तस्यायमतुलः शब्दो जाह्नवीमभिवर्तते वारिसङ्क्षोभजो रामप्रणामं नियतः कुरु। ताभ्यां तु तावुभौ कृत्वा प्रणाममतिधार्मिकौ तीरं दक्षिणमासाद्य जग्मतुर्लघुविक्रमौ। सवनं घोरसङ्काशं दृष्ट्वा नृपवरात्मजः आविप्रहतमैक्ष्वाकः पप्रच्छ मुनिपुङ्गवम् अहो वनमिदं दुर्गं झिल्लिकागणनादितं भैरवैः श्वापदैः कीर्णं शाकुन्तैर्दारुणारवैः नानाप्रकारैर्शकुनैर्वाश्यद्भिर्भैरवस्वनैः सिंहव्याघ्रवराहैश्च वारणैश्चोपशोभितं धवाश्वकर्णखदिरैर्बिल्वतिन्दुलपाटलैः सङ्कीर्णं बदरीभिश्च किन्वेतद्दारुणं वनं। तमुवाच महातेजा विश्वामित्रो महामुनिः श्रूयतामत्सकाकुत्स्थ यस्यैतद्दारुणं वनं। एतौ जनपदौ स्फीतौ पूर्वमास्तान्नरोत्तम मलदाश्च करुश्चाश्च देवनिर्माणनिर्मितौ पुरा वृत्रवधे राममलेन सामाभिप्लुतं। क्षुधा चैव सहस्राक्षं ब्रह्महत्या समाविशत तमिन्द्रं स्नापयन् देवा ऋषयश्च तपोधनाः कलशैः स्नापयामासुः मलं चास्य प्रमोचयन् इह भूम्यामलं दत्त्वा कारुषमेव च शरीरजं महेन्द्रस्य ततो हर्षं प्रपेदिरे निर्मलो निष्करुषश्च शुचिरिन्द्रो यदाभवत् ददौ देवस्य सुप्रीतो वरं प्राभुरनुत्तमम्। इमौ जनपदौ स्फीतौ ख्यातिं लोके गमिष्यतः मलदाश्च करुषाश्च ममाङ्गमलधारिणौ साधु साध्विति तन्देवाः पाकशासनमब्रुवन्। देशस्य पूजां तान् दृष्ट्वा कृतां शक्रेण धीमता एतौ जनपदौ स्फीतौ दीर्घकालमरिन्दमा मलदाश्च करुषाश्च मुदितौ धनधान्यतः। कस्यचित्वथ कालस्य यक्षी वै कामरूपिणी बलं नाकसहस्रस्य धारयन्ती तदाख्यभूत्। ताटका नाम भद्रन्ते भार्या सुन्दस्य धीमतः मारीचो राक्षसः पुत्रो यस्याः शक्रपराक्रमः वृत्तबाहुर्महाशीर्षो विपुलास्यतनुर्महान् राक्षसो भैरवाकारो नित्यं त्रासयते प्रजाः। इमौ जनपदौ नित्यं विनाशयति राघव मलदांश्च करुषांश्च ताटका दुष्टचारिणी सेयं पन्थानमावृत्य वसत्यर्थयोजने इत एव च गन्तव्यं। ताटकाया वनं यतः स्वबाहुबलमाश्रित्य जहीमां दुष्टचारिणीं मन्नियोगामिदं देशं कुरु निष्कण्टकं पुनः न हि कश्चिदिमं देशं शक्नोत्यागन्तुमीदृशं। यक्षिण्या घोरया राम उत्सादितमसह्यया एतत्ते सर्वमाख्यातं यथैतद्दारुणं वनं। यक्ष्या चोत्सादितं सर्वम् अद्यापि न निवर्तते। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये बालकाण्डे ताटकावनप्रवेशन्नाम चतुर्विंशः सर्गः।